ॐ परं तत्त्वाय नारायणाय गुरुभ्यो नमः। ॐ परं तत्त्वाय नारायणाय गुरुभ्यो नमः। ओम नमो भगवती, ओम नमो वीर प्रताप विजय भगवती बगलामुखी। मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादि केशपर्यन्तं स्तंभय स्तंभय। खेम किं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष। दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष। पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष। उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष। ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष। पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष। सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच। स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती, ओम नमो वीर प्रताप विजय भगवती बगलामुखी। मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादि केशपर्यन्तं स्तंभय स्तंभय। खेम किं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष। दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष। पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष। उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष। ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष। पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष। सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच। स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती, ओम नमो वीर प्रताप विजय भगवती बगलामुखी। मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादि केशपर्यन्तं स्तंभय स्तंभय। खेम किं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष। दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष। पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष। उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष। ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष। पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष। सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच। स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती, ओम नमो वीर प्रताप विजय भगवती बगलामुखी। मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादि केशपर्यन्तं स्तंभय स्तंभय। खेम किं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष। दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष। पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष। उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष। ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष। पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष। सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच। स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वंदे वंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं वंदे वंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं वंदे वंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं वंदे वंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं वंदे वंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं वंदे वंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रु पलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे कें किं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वंदे वंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं वंदे वंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं वंदे वंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं वंदे वंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं वंदे वंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं वंदे वंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रु पलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे कें किं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वंदे वंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं वंदे वंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं वंदे वंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं वंदे वंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं वंदे वंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं वंदे वंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रु पलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे कें किं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वंदे वंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं वंदे वंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं वंदे वंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं वंदे वंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं वंदे वंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं वंदे वंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रु पलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे कें किं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वंदे वंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं वंदे वंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं वंदे वंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं वंदे वंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं वंदे वंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं वंदे वंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रु पलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी। मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय केम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय केम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय केम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय केम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय केम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां देवतानां शाकिनी डाकिनी ग्रहाणां पूर्वदिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष, दक्षिणदिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष, पश्चिमदिशं वन्दे वन्दे स्वप्नवार्ताली मां रक्ष रक्ष, उत्तरदिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष, ऊर्ध्वदिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष, पातालदिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष, सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम खीं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्ममंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष, दक्षिण दिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष, पश्चिम दिशं वन्दे वन्दे स्वप्न वार्ताली मां रक्ष रक्ष, उत्तर दिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष, ऊर्ध्व दिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष, पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष, सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम खीं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्ममंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष, दक्षिण दिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष, पश्चिम दिशं वन्दे वन्दे स्वप्न वार्ताली मां रक्ष रक्ष, उत्तर दिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष, ऊर्ध्व दिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष, पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष, सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम खीं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्ममंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष, दक्षिण दिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष, पश्चिम दिशं वन्दे वन्दे स्वप्न वार्ताली मां रक्ष रक्ष, उत्तर दिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष, ऊर्ध्व दिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष, पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष, सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम खीं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्ममंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष, दक्षिण दिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष, पश्चिम दिशं वन्दे वन्दे स्वप्न वार्ताली मां रक्ष रक्ष, उत्तर दिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष, ऊर्ध्व दिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष, पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष, सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकालिमां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खें खीं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकालिमां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खें खीं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकालिमां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खें खीं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकालिमां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खें खीं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकालिमां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी। मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय। खेम खीम मारे मारे परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्तालिमां रक्ष रक्ष। दक्षिण दिशं बंदे बंदे किरात वार्तालिमां रक्ष रक्ष। पश्चिम दिशं बंदे बंदे स्वप्न वार्तालिमां रक्ष रक्ष। उत्तर दिशं बंदे बंदे भद्रकालिमां रक्ष रक्ष। ऊर्ध्व दिशं बंदे बंदे उग्रकालिमां रक्ष रक्ष। पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष। सकल रोगान विनाशं विनाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु। शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय। खेम खीम मारे मारे परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्तालिमां रक्ष रक्ष। दक्षिण दिशं बंदे बंदे किरात वार्तालिमां रक्ष रक्ष। पश्चिम दिशं बंदे बंदे स्वप्न वार्तालिमां रक्ष रक्ष। उत्तर दिशं बंदे बंदे भद्रकालिमां रक्ष रक्ष। ऊर्ध्व दिशं बंदे बंदे उग्रकालिमां रक्ष रक्ष। पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष। सकल रोगान विनाशं विनाशय शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु। शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय। खेम खीम मारे मारे परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्तालिमां रक्ष रक्ष। दक्षिण दिशं बंदे बंदे किरात वार्तालिमां रक्ष रक्ष। पश्चिम दिशं बंदे बंदे स्वप्न वार्तालिमां रक्ष रक्ष। उत्तर दिशं बंदे बंदे भद्रकालिमां रक्ष रक्ष। ऊर्ध्व दिशं बंदे बंदे उग्रकालिमां रक्ष रक्ष। पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष। सकल रोगान विनाशं विनाशय शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु। शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय। खेम खीम मारे मारे परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्तालिमां रक्ष रक्ष। दक्षिण दिशं बंदे बंदे किरात वार्तालिमां रक्ष रक्ष। पश्चिम दिशं बंदे बंदे स्वप्न वार्तालिमां रक्ष रक्ष। उत्तर दिशं बंदे बंदे भद्रकालिमां रक्ष रक्ष। ऊर्ध्व दिशं बंदे बंदे उग्रकालिमां रक्ष रक्ष। पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष। सकल रोगान विनाशं विनाशय शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु। शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय। खेम खीम मारे मारे परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां। वार्तालिमां शाकिनी डाकिनी ग्रहाणां पूर्वदिशं वन्दे वन्दे वार्तालिमां रक्ष रक्ष दक्षिणदिशं वन्दे वन्दे किरात वार्तालिमां रक्ष रक्ष पश्चिमदिशं वन्दे वन्दे स्वप्नवार्तालिमां रक्ष रक्ष उत्तरदिशं वन्दे वन्दे भद्रकालिमां रक्ष रक्ष ऊर्ध्वदिशं वन्दे वन्दे उग्रकालिमां रक्ष रक्ष पातालदिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून् दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून् उच्चाटय उच्चाटय ह्लीं फट् स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम खीं मारे मारे परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकालिमां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून् दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून् उच्चाटय उच्चाटय ह्लीं फट् स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम खीं मारे मारे परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकालिमां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून् दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून् उच्चाटय उच्चाटय ह्लीं फट् स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम खीं मारे मारे परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकालिमां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून् दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून् उच्चाटय उच्चाटय ह्लीं फट् स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम खीं मारे मारे परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकालिमां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून् दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून् उच्चाटय उच्चाटय ह्लीं फट् स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य सर्वांगेषु केशादिपान्तं पदादि केशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचा नाम शाकिनी डाकिनी ग्रहणाम पूर्व दिशम बंदे बंदे वार्ताली माम रक्ष रक्ष दक्षिण दिशम बंदे बंदे किरात वार्ताली माम रक्ष रक्ष पश्चिम दिशम बंदे बंदे स्वप्न वार्ताली माम रक्ष रक्ष उत्तर दिशम बंदे बंदे भद्रकाली माम रक्ष रक्ष ऊर्ध्व दिशम बंदे बंदे उग्रकाली माम रक्ष रक्ष पाताल दिशम बंदे बंदे बगला परमेश्वरी माम रक्ष रक्ष सकल रोगान विनाशम नाश शत्रु पलायनम पंचयोजन मध्ये राजन स्वपचम कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य सर्वांगेषु केशादिपान्तं पदादि केशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचा नाम शाकिनी डाकिनी ग्रहणाम पूर्व दिशम बंदे बंदे वार्ताली माम रक्ष रक्ष दक्षिण दिशम बंदे बंदे किरात वार्ताली माम रक्ष रक्ष पश्चिम दिशम बंदे बंदे स्वप्न वार्ताली माम रक्ष रक्ष उत्तर दिशम बंदे बंदे भद्रकाली माम रक्ष रक्ष ऊर्ध्व दिशम बंदे बंदे उग्रकाली माम रक्ष रक्ष पाताल दिशम बंदे बंदे बगला परमेश्वरी माम रक्ष रक्ष सकल रोगान विनाशम नाश शत्रु पलायनम पंचयोजन मध्ये राजन स्वपचम कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य सर्वांगेषु केशादिपान्तं पदादि केशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचा नाम शाकिनी डाकिनी ग्रहणाम पूर्व दिशम बंदे बंदे वार्ताली माम रक्ष रक्ष दक्षिण दिशम बंदे बंदे किरात वार्ताली माम रक्ष रक्ष पश्चिम दिशम बंदे बंदे स्वप्न वार्ताली माम रक्ष रक्ष उत्तर दिशम बंदे बंदे भद्रकाली माम रक्ष रक्ष ऊर्ध्व दिशम बंदे बंदे उग्रकाली माम रक्ष रक्ष पाताल दिशम बंदे बंदे बगला परमेश्वरी माम रक्ष रक्ष सकल रोगान विनाशम नाश शत्रु पलायनम पंचयोजन मध्ये राजन स्वपचम कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य सर्वांगेषु केशादिपान्तं पदादि केशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचा नाम शाकिनी डाकिनी ग्रहणाम पूर्व दिशम बंदे बंदे वार्ताली माम रक्ष रक्ष दक्षिण दिशम बंदे बंदे किरात वार्ताली माम रक्ष रक्ष पश्चिम दिशम बंदे बंदे स्वप्न वार्ताली माम रक्ष रक्ष उत्तर दिशम बंदे बंदे भद्रकाली माम रक्ष रक्ष ऊर्ध्व दिशम बंदे बंदे उग्रकाली माम रक्ष रक्ष पाताल दिशम बंदे बंदे बगला परमेश्वरी माम रक्ष रक्ष सकल रोगान विनाशम नाश शत्रु पलायनम पंचयोजन मध्ये राजन स्वपचम कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य सर्वांगेषु केशादिपान्तं पदादि केशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचा नाम। भैरवानां शाकिनी डाकिनी ग्रहाणां पूर्वदिशं वन्दे वन्दे वार्तालिमां रक्ष रक्ष दक्षिणदिशं वन्दे वन्दे किरात वार्तालिमां रक्ष रक्ष पश्चिमदिशं वन्दे वन्दे स्वप्नवार्तालिमां रक्ष रक्ष उत्तरदिशं वन्दे वन्दे भद्रकालिमां रक्ष रक्ष ऊर्ध्वदिशं वन्दे वन्दे उग्रकालिमां रक्ष रक्ष पातालदिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम खीं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकालिमां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम खीं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकालिमां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम खीं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकालिमां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम खीं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकालिमां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य जानी सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्तालिमां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकालिमां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य जानी सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्तालिमां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकालिमां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य जानी सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्तालिमां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकालिमां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य जानी सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्तालिमां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकालिमां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य जानी सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खें खीं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खें खीं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खें खीं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खें खीं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्तालिमां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकालिमां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं विनाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्तालिमां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकालिमां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं विनाशय शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्तालिमां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकालिमां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं विनाशय शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्तालिमां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकालिमां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं विनाशय शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां देवतानां शाकिनी डाकिनी ग्रहाणां पूर्वदिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष, दक्षिणदिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष, पश्चिमदिशं वन्दे वन्दे स्वप्नवार्ताली मां रक्ष रक्ष, उत्तरदिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष, ऊर्ध्वदिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष, पातालदिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष, सकल रोगान् विनाशं विनाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खें खीं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष, दक्षिण दिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष, पश्चिम दिशं वन्दे वन्दे स्वप्न वार्ताली मां रक्ष रक्ष, उत्तर दिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष, ऊर्ध्व दिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष, पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष, सकल रोगान् विनाशं विनाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खें खीं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष, दक्षिण दिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष, पश्चिम दिशं वन्दे वन्दे स्वप्न वार्ताली मां रक्ष रक्ष, उत्तर दिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष, ऊर्ध्व दिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष, पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष, सकल रोगान् विनाशं विनाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खें खीं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष, दक्षिण दिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष, पश्चिम दिशं वन्दे वन्दे स्वप्न वार्ताली मां रक्ष रक्ष, उत्तर दिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष, ऊर्ध्व दिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष, पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष, सकल रोगान् विनाशं विनाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खें खीं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष, दक्षिण दिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष, पश्चिम दिशं वन्दे वन्दे स्वप्न वार्ताली मां रक्ष रक्ष, उत्तर दिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष, ऊर्ध्व दिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष, पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष, सकल रोगान् विनाशं विनाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय केम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय केम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय केम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय केम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय केम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं नाशय नाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण। ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचा नाम शाकिनी डाकिनी ग्रहाणाम पूर्व दिशम बंदे बंदे वार्ताली माम रक्ष रक्ष दक्षिण दिशम बंदे बंदे किरात वार्ताली माम रक्ष रक्ष पश्चिम दिशम बंदे बंदे स्वप्न वार्ताली माम रक्ष रक्ष उत्तर दिशम बंदे बंदे भद्रकाली माम रक्ष रक्ष ऊर्ध्व दिशम बंदे बंदे उग्रकाली माम रक्ष रक्ष पाताल दिशम बंदे बंदे बगला परमेश्वरी माम रक्ष रक्ष सकल रोगान विनाशम नाश शत्रुपलायनम पंचयोजन मध्ये राजन स्वपचम कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचा नाम शाकिनी डाकिनी ग्रहाणाम पूर्व दिशम बंदे बंदे वार्ताली माम रक्ष रक्ष दक्षिण दिशम बंदे बंदे किरात वार्ताली माम रक्ष रक्ष पश्चिम दिशम बंदे बंदे स्वप्न वार्ताली माम रक्ष रक्ष उत्तर दिशम बंदे बंदे भद्रकाली माम रक्ष रक्ष ऊर्ध्व दिशम बंदे बंदे उग्रकाली माम रक्ष रक्ष पाताल दिशम बंदे बंदे बगला परमेश्वरी माम रक्ष रक्ष सकल रोगान विनाशम नाश शत्रुपलायनम पंचयोजन मध्ये राजन स्वपचम कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचा नाम शाकिनी डाकिनी ग्रहाणाम पूर्व दिशम बंदे बंदे वार्ताली माम रक्ष रक्ष दक्षिण दिशम बंदे बंदे किरात वार्ताली माम रक्ष रक्ष पश्चिम दिशम बंदे बंदे स्वप्न वार्ताली माम रक्ष रक्ष उत्तर दिशम बंदे बंदे भद्रकाली माम रक्ष रक्ष ऊर्ध्व दिशम बंदे बंदे उग्रकाली माम रक्ष रक्ष पाताल दिशम बंदे बंदे बगला परमेश्वरी माम रक्ष रक्ष सकल रोगान विनाशम नाश शत्रुपलायनम पंचयोजन मध्ये राजन स्वपचम कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचा नाम शाकिनी डाकिनी ग्रहाणाम पूर्व दिशम बंदे बंदे वार्ताली माम रक्ष रक्ष दक्षिण दिशम बंदे बंदे किरात वार्ताली माम रक्ष रक्ष पश्चिम दिशम बंदे बंदे स्वप्न वार्ताली माम रक्ष रक्ष उत्तर दिशम बंदे बंदे भद्रकाली माम रक्ष रक्ष ऊर्ध्व दिशम बंदे बंदे उग्रकाली माम रक्ष रक्ष पाताल दिशम बंदे बंदे बगला परमेश्वरी माम रक्ष रक्ष सकल रोगान विनाशम नाश शत्रुपलायनम पंचयोजन मध्ये राजन स्वपचम कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचा नाम शाकिनी डाकिनी ग्रहाणाम पूर्व दिशम बंदे बंदे वार्ताली माम रक्ष रक्ष दक्षिण दिशम बंदे बंदे किरात वार्ताली माम रक्ष रक्ष पश्चिम दिशम बंदे बंदे स्वप्न वार्ताली माम रक्ष रक्ष उत्तर दिशम बंदे बंदे भद्रकाली माम रक्ष रक्ष ऊर्ध्व दिशम बंदे बंदे उग्रकाली माम रक्ष रक्ष पाताल दिशम बंदे बंदे बगला परमेश्वरी माम रक्ष रक्ष सकल रोगान विनाशम नाश शत्रुपलायनम पंचयोजन मध्ये राजन स्वपचम कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचा नाम शाकिनी डाकिनी ग्रहाणाम पूर्व दिशम बंदे बंदे वार्ताली माम रक्ष रक्ष दक्षिण दिशम बंदे बंदे किरात वार्ताली माम रक्ष रक्ष पश्चिम दिशम बंदे बंदे स्वप्न वार्ताली माम रक्ष रक्ष उत्तर दिशम बंदे बंदे भद्रकाली माम रक्ष रक्ष ऊर्ध्व दिशम बंदे बंदे उग्रकाली माम रक्ष रक्ष पाताल दिशम बंदे बंदे बगला परमेश्वरी माम रक्ष रक्ष सकल रोगान विनाशम नाश शत्रु पलायनम पंचयोजन मध्ये राजन स्वपचम कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचा नाम शाकिनी डाकिनी ग्रहाणाम पूर्व दिशम बंदे बंदे वार्ताली माम रक्ष रक्ष दक्षिण दिशम बंदे बंदे किरात वार्ताली माम रक्ष रक्ष पश्चिम दिशम बंदे बंदे स्वप्न वार्ताली माम रक्ष रक्ष उत्तर दिशम बंदे बंदे भद्रकाली माम रक्ष रक्ष ऊर्ध्व दिशम बंदे बंदे उग्रकाली माम रक्ष रक्ष पाताल दिशम बंदे बंदे बगला परमेश्वरी माम रक्ष रक्ष सकल रोगान विनाशम नाश शत्रु पलायनम पंचयोजन मध्ये राजन स्वपचम कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचा नाम शाकिनी डाकिनी ग्रहाणाम पूर्व दिशम बंदे बंदे वार्ताली माम रक्ष रक्ष दक्षिण दिशम बंदे बंदे किरात वार्ताली माम रक्ष रक्ष पश्चिम दिशम बंदे बंदे स्वप्न वार्ताली माम रक्ष रक्ष उत्तर दिशम बंदे बंदे भद्रकाली माम रक्ष रक्ष ऊर्ध्व दिशम बंदे बंदे उग्रकाली माम रक्ष रक्ष पाताल दिशम बंदे बंदे बगला परमेश्वरी माम रक्ष रक्ष सकल रोगान विनाशम नाश शत्रु पलायनम पंचयोजन मध्ये राजन स्वपचम कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचा नाम शाकिनी डाकिनी ग्रहाणाम पूर्व दिशम बंदे बंदे वार्ताली माम रक्ष रक्ष दक्षिण दिशम बंदे बंदे किरात वार्ताली माम रक्ष रक्ष पश्चिम दिशम बंदे बंदे स्वप्न वार्ताली माम रक्ष रक्ष उत्तर दिशम बंदे बंदे भद्रकाली माम रक्ष रक्ष ऊर्ध्व दिशम बंदे बंदे उग्रकाली माम रक्ष रक्ष पाताल दिशम बंदे बंदे बगला परमेश्वरी माम रक्ष रक्ष सकल रोगान विनाशम नाश शत्रु पलायनम पंचयोजन मध्ये राजन स्वपचम कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे कें किं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे कें किं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे कें किं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे कें किं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष दक्षिण दिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं वन्दे वन्दे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी। मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादि केशपर्यन्तं स्तंभय स्तंभय। खेम किम मारे मारे परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्तालिमां रक्ष रक्ष। दक्षिण दिशं बंदे बंदे किरात वार्तालिमां रक्ष रक्ष। पश्चिम दिशं बंदे बंदे स्वप्न वार्तालिमां रक्ष रक्ष। उत्तर दिशं बंदे बंदे भद्रकालिमां रक्ष रक्ष। ऊर्ध्व दिशं बंदे बंदे उग्रकालिमां रक्ष रक्ष। पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष। सकल रोगान विनाशं विनाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादि केशपर्यन्तं स्तंभय स्तंभय। खेम किम मारे मारे परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्तालिमां रक्ष रक्ष। दक्षिण दिशं बंदे बंदे किरात वार्तालिमां रक्ष रक्ष। पश्चिम दिशं बंदे बंदे स्वप्न वार्तालिमां रक्ष रक्ष। उत्तर दिशं बंदे बंदे भद्रकालिमां रक्ष रक्ष। ऊर्ध्व दिशं बंदे बंदे उग्रकालिमां रक्ष रक्ष। पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष। सकल रोगान विनाशं विनाशय शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादि केशपर्यन्तं स्तंभय स्तंभय। खेम किम मारे मारे परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्तालिमां रक्ष रक्ष। दक्षिण दिशं बंदे बंदे किरात वार्तालिमां रक्ष रक्ष। पश्चिम दिशं बंदे बंदे स्वप्न वार्तालिमां रक्ष रक्ष। उत्तर दिशं बंदे बंदे भद्रकालिमां रक्ष रक्ष। ऊर्ध्व दिशं बंदे बंदे उग्रकालिमां रक्ष रक्ष। पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष। सकल रोगान विनाशं विनाशय शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादि केशपर्यन्तं स्तंभय स्तंभय। खेम किम मारे मारे परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्तालिमां रक्ष रक्ष। दक्षिण दिशं बंदे बंदे किरात वार्तालिमां रक्ष रक्ष। पश्चिम दिशं बंदे बंदे स्वप्न वार्तालिमां रक्ष रक्ष। उत्तर दिशं बंदे बंदे भद्रकालिमां रक्ष रक्ष। ऊर्ध्व दिशं बंदे बंदे उग्रकालिमां रक्ष रक्ष। पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष। सकल रोगान विनाशं विनाशय शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादि केशपर्यन्तं स्तंभय स्तंभय। खेम किम मारे मारे परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वंदे वंदे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वंदे वंदे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वंदे वंदे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वंदे वंदे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वंदे वंदे उग्रकालिमां रक्ष रक्ष पाताल दिशं वंदे वंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खें खीं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वंदे वंदे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वंदे वंदे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वंदे वंदे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वंदे वंदे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वंदे वंदे उग्रकालिमां रक्ष रक्ष पाताल दिशं वंदे वंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खें खीं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वंदे वंदे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वंदे वंदे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वंदे वंदे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वंदे वंदे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वंदे वंदे उग्रकालिमां रक्ष रक्ष पाताल दिशं वंदे वंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खें खीं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वंदे वंदे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वंदे वंदे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वंदे वंदे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वंदे वंदे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वंदे वंदे उग्रकालिमां रक्ष रक्ष पाताल दिशं वंदे वंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खें खीं मार मार परमंत्र परयंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वंदे वंदे वार्तालिमां रक्ष रक्ष दक्षिण दिशं वंदे वंदे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं वंदे वंदे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं वंदे वंदे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं वंदे वंदे उग्रकालिमां रक्ष रक्ष पाताल दिशं वंदे वंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं विनाशय शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं विनाशय शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं विनाशय शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं विनाशय शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्योदाकटिजानि सर्वाङ्गेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय खेम किं मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां देवतानां शाकिनी डाकिनी ग्रहाणां पूर्वदिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष, दक्षिणदिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष, पश्चिमदिशं वन्दे वन्दे स्वप्नवार्ताली मां रक्ष रक्ष, उत्तरदिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष, ऊर्ध्वदिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष, पातालदिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष, सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम खीं मारे मारे परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष, दक्षिण दिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष, पश्चिम दिशं वन्दे वन्दे स्वप्न वार्ताली मां रक्ष रक्ष, उत्तर दिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष, ऊर्ध्व दिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष, पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष, सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम खीं मारे मारे परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष, दक्षिण दिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष, पश्चिम दिशं वन्दे वन्दे स्वप्न वार्ताली मां रक्ष रक्ष, उत्तर दिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष, ऊर्ध्व दिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष, पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष, सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम खीं मारे मारे परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष, दक्षिण दिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष, पश्चिम दिशं वन्दे वन्दे स्वप्न वार्ताली मां रक्ष रक्ष, उत्तर दिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष, ऊर्ध्व दिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष, पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष, सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभे स्तंभे खेम खीं मारे मारे परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं वन्दे वन्दे वार्ताली मां रक्ष रक्ष, दक्षिण दिशं वन्दे वन्दे किरात वार्ताली मां रक्ष रक्ष, पश्चिम दिशं वन्दे वन्दे स्वप्न वार्ताली मां रक्ष रक्ष, उत्तर दिशं वन्दे वन्दे भद्रकाली मां रक्ष रक्ष, ऊर्ध्व दिशं वन्दे वन्दे उग्रकाली मां रक्ष रक्ष, पाताल दिशं वन्दे वन्दे बगला परमेश्वरी मां रक्ष रक्ष, सकल रोगान् विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी। मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय। खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष। दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष। पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष। उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष। ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष। पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष। सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु। शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय। खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष। दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष। पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष। उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष। ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष। पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष। सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु। शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय। खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष। दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष। पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष। उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष। ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष। पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष। सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु। शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय। खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्ताली मां रक्ष रक्ष। दक्षिण दिशं बंदे बंदे किरात वार्ताली मां रक्ष रक्ष। पश्चिम दिशं बंदे बंदे स्वप्न वार्ताली मां रक्ष रक्ष। उत्तर दिशं बंदे बंदे भद्रकाली मां रक्ष रक्ष। ऊर्ध्व दिशं बंदे बंदे उग्रकाली मां रक्ष रक्ष। पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष। सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु। शत्रून दह दह पच पच स्तंभय स्तंभय मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा। ओम नमो भगवती ओम नमो वीर प्रताप विजय भगवती बगलामुखी मम सर्वनिंदकानां सर्वदुष्टानां वाचं मुखं पदं स्तंभे जिह्वां मुद्र मुद्र बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु। आत्मविरोधिनां शत्रूणां शिरोल्लाटं मुखं नेत्रकर्णनासिकोरुपद अणुनु दन्तोष्ठ जिह्वा तालु गुह्य उदाकटिजानि सर्वांगेषु केशादिपान्तं पदादिकेशपर्यन्तं स्तंभय स्तंभय। खेम खीम मार मार परमंत्र पर्यंत्र परतंत्राणि छेदे छेदे आत्मतंत्राणि रक्ष रक्ष। ग्रहं निवार निवार व्याधिं विनाशय विनाशय दुःखं हर हर दारिद्र्यं निवार निवार सर्वमंत्र स्वरूपिणी। दुष्ग्रह भूतग्रह पाषाण ग्रह सर्व चांडाल ग्रह यक्ष किन्नर किम पुरुष ग्रह भूत प्रेत पिशाचानां शाकिनी डाकिनी ग्रहाणां पूर्व दिशं बंदे बंदे वार्तालिमां रक्ष रक्ष दक्षिण दिशं बंदे बंदे किरात वार्तालिमां रक्ष रक्ष पश्चिम दिशं बंदे बंदे स्वप्न वार्तालिमां रक्ष रक्ष उत्तर दिशं बंदे बंदे भद्रकालिमां रक्ष रक्ष ऊर्ध्व दिशं बंदे बंदे उग्रकालिमां रक्ष रक्ष पाताल दिशं बंदे बंदे बगला परमेश्वरी मां रक्ष रक्ष सकल रोगान विनाशं नाश शत्रुपलायनं पंचयोजन मध्ये राजन स्वपचं कुरु कुरु शत्रून दह दह पच पच स्तंभ स्तंभ मोय मोय आकर्षय आकर्षय मम शत्रून उच्चाटय उच्चाटय ह्लीं फट स्वाहा।